भगवन् सर्वधर्मज्ञ सर्वशास्त्रागमादिषु आपदुद्धारणं मन्त्रं सर्वसिद्धिप्रदं नृणाम्। सर्वेषां चैव भूतानां हितार्थं वाञ्छितं मया विशेषतस्तु राज्ञां वै शान्तिपुष्टिप्रसाधनम्। अङ्गन्यासकरन्यासा बीजन्याससमन्वितं वक्तुमर्हसि देवेश ममाहर्षविवर्धनम्। श्रीभगवानुवाच। शृणु देवी महामन्त्रमापदुद्धारहेतुकम् सर्वदुःखप्रशमनं सर्वशक्ति।